बलसमेत बलानुगतो भवान् पुरमगाहत भीष्मकमानितः विजसुतं स्वरूपागमवादिनं धृतरसा तरसा प्रणनाम सा भुवनकान्तमवेक्ष भवत्पुनर्नृपसुतस्य निशम्य सचेष्टितं विपुलखेदजुषां पुरवासिनां सरुदितैरुदितैरगमन्निशा तदनु वन्दितुमिन्दुमुखी शिवां विहितमङ्गलभूषणभासुरा निरगमद्भवदर्पितजीविता स्वपुरतः पुरतः सुभटावृताम् कुलवधूभिरुपेत्य कुमारिका गिरिसुतां परिपूज्य च सादरं मुहुरयाचत तत्पदपङ्कजे निपतिता पतितां तव केवलम् समवलोककुतूहलसङ्कुले नृपकुले निवृतं त्वयि च स्थिते नृपसुता निरगाद्गिरिजालयात् सुरुचिरं रुचिरं जितधिमुखा भुवनमोहनरूपरुचा तदा विभजिताखिलराजकदम्बया त्वमपि देवकटाक्षविमोक्षणैः प्रमदया मदया च कृपे मनाक क्वनु गमिष्यसि चन्द्रमुखीति तां सरसमेत्यकरेण हरन् क्षणात् समधिरोप्यरतं त्वमपावृता भुवि ततो विततो निनदो द्विषां क्वनु गतः पशुपालयिति क्रुधा कृतरणाय दुभिश्चदिता नृपाः न तु भवानुदचार्य ततैरवो विशुनकैः केसरी तदनु रुक्मिणमागतमाहवे वधमुपेक्ष निबध्य विरूपयन् हृतमदं परिमोच्य बलोक्तिभिः पुरमया रमया सह कान्तया नवसमागमलज्जितमानसां प्रणयकौतुकशृम्भितमन्वथाम् अरमयः खलु नाथयता सुखं रहसितां हसितां शूलसन्मुखीं विविधनर्मभिरेव महर्निशं प्रमदमाकलयन् पुनरेकदा ऋजुमतेः किल वक्रगिरा भवान् वरतनोरतनोदतिलोलतां तदधिकैरसलालनकौशलैः प्रणयिनीमधिकं सुखयन्निमाम् अयि मुकुन्द भवच्चरितानि नः प्रगदतां गदतान्तिमपाकुरु अयि मुकुन्द भवच्चरितानि नः प्रगदतां गदतान्तिमपाकुरु।